ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि
तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्।
ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि
तन्नो विठ्ठल प्रचोदयात्। ॐ रुक्मिणीपते च विद्महे भक्तदर्शनाय च धीमहि तन्नो विठ्ठल प्रचोदयात्।